Good evening to all. Welcome to Ayur Heart. I am Fatima Muazzami Peiro. I am studying Ayurveda at National Institute of Ayurveda. Today we are going to continue our Charaka Samhita chanting. We will start from chapter 18. We already finished chapter 17 with Dr. Ashwini. Now I'm going to invite her to start our chanting from chapter 18. Samhita Chikitsastan, chapter 18. Namaste, Dr. Ashwini. Namaste. Thank you. Please let me turn off the commenting for chanting. Okay. Chapter 18, Charak Samhita Chikitsastan. Okay, let us start now. Dr. Ashwini will read once. After Dr. Ashwini, we all will repeat. Okay. अष्टादशोऽध्यायः अष्टादशोऽध्यायः अथाथ कासचिकित्सितं व्याख्यास्यामः अथासचिकित्सितं व्याख्यास्यामः इति हस्माः भगवानात्रेयः इति हस्माः भगवानात्रेयः तपसा यशसा धृत्या तपसा यशसा धृत्या धिया च परयान्वितः धिया च परयान्वितः आत्रेयः कासशान्त्यर्थम् आत्रेय कासशान्त्यार्थम् प्राह सिद्धं चिकित्सितम् प्राहसितं चिकित्सितम् वातादिजास्त्रयो ये च वातचित्ताश्रयो ये च क्षतजः क्षयजस्तथा ततजक्षयजसस्तथा पञ्चैते स्युनृणां कासा पञ्चैते स्युर्निर्नां कासा वर्धमानः क्षयप्रदाः वर्तमानक्षयप्रदाः पूर्वरूपं भवेत् तेषाम् पूर्वरूपं भवेत् तेषाम् शूकपूर्णगलास्यता शूकपूर्णगलास्यथा कण्ठे कण्डूश्च भोज्यानाम् कण्ठे कन्दूषभोज्यानाम् अवरोधश्च जायते अवरोधश्च जायते अध प्रतिहतो वायुः अतः प्रतिहतो वायु ऊर्ध्वस्रोतः समाश्रितः ऊर्ध्वस्रोतः समाश्रितः उदानभावमापन्ना उदानभावमापन्ना कण्ठे सक्तस्तथोरसि कन्ते सक्तस्तथोरसि आविश्य शिरसस्खानि आविश्य शिरसस्कानि सर्वाणि प्रतिपूरयन् सर्वाणि प्रतिपूरयन् आबन्धन्नाक्षिपन् देहम् आपञ्जन्नाक्षिपन् देहम्
हनुमन्ये तथाक्षिणी हनुमन्ये तथाक्षिणी नेत्रे पृष्ठमुरः पार्श्वे नेत्रे पृष्ठमुरः पार्श्वे निर्भुज्यस्तम्भयंस्ततः निर्पूज्यस्तं भयंस्ततः शुष्को वासकफो वापि शुष्को वासकफो वापि कसनात् कास उच्यते कथनोत्कोस उच्यते प्रतिघातविशेषेण प्रतिघातविशेषेण तस्य वायुः सरंहसः तस्य वायो सरंहसः वेदनाशब्दवैशिष्ट्यम् वेदनो शब्दवैशिष्टम् कासानामुपजायते कासानाम् उपजायते रूक्षशीतकषायाल्प शीतकषायाल्पा प्रमितानशनं स्त्रियः प्रमितानशनं स्त्रिया वेगधारणमायासो वेगतोरणमोऽयसो वातकासप्रवर्तकाः पातकासप्रवर्तकाः हृत्पार्श्वोर्हशिरः शूल पार्श्वोदर्शिरः शूला वरभेदकरो भृशम् वरभेदकरो वृषम् शुष्कोऽधः कण्ठवक्त्रस्य स्फोरकण्ठवक्त्रस्य हृष्टलोम्नः प्रताम्यतः कृष्णलोम्न प्रयाम्यत् प्रथाम्यथ निर्घोषदैन्यस्तनना निर्घोषनैर्यस्तनदा दौर्बल्यक्षोभमोहकृत् दौर्बल्यक्षोभमोहकृत् शुष्ककासः कफं शुष्कम् शुष्ककासकफं शुष्कम् पृच्छान्मुक्त्वाल्पतां व्रजेत् कृच्छ्रान्मुक्त्वाल्पतां व्रजेत् स्निग्धां ललवणोष्णैश्च विनिक्तां ललवनोष्णैश्च भुक्तपीठैः प्रशाम्यति उक्तपीठे प्रशाम्यति ऊर्ध्ववातस्य जीर्णेन्ने ऊर्ध्ववातस्य जीर्णेन वेगवान् मारुतो भवेत् वेगवान् मारुतो भवेत् कटुकोष्णविदाह्यम्ल कटुकोष्णविदाह्यम्ला क्षाराणामतिसेवनम् चाराणामतिसेवनम् पित्तकासकरं क्रोध तकासकरं क्रोधा सन्तापश्चाग्निसूर्यजः सन्तापश्चाग्निसूर्यजः पीतनिष्ठीवनाक्षित्वम् शीतनिष्ठीवनाक्षित्वम् तिक्तास्य त्वं स्वरामयः तास्यत्वं स्वरामय उरोधूमायनं तृष्णा धूमायनं तृष्णा दाहो मोहो रुचिर्भ्रमः दाहो मोहो रुचिर्भ्रमा प्रततं कासमानश्च
कथं कौसमानश्च ज्योतिषीव च पश्यति ज्योतिंषिव च पश्यति श्लेष्माणं पित्तसंसृष्टम् श्लेष्मानं पित्तसंसृष्टम् निष्ठीवति च पैत्तिके निष्ठीवति च पैथिके गुर्वभिष्यन्ति मधुर पूर्वभिष्यन्ति मधुरा स्निग्धस्वप्नाविचेष्टनैः विनिक्तस्वप्नो विचेष्टनैः वृद्धश्लेष्मानिलं वृद्ध्वा वृत्तश्लेष्मानिलं मृत्वा अपकासं करोति हि अपकोसं करोति हि मन्दाग्नित्वा रुचिच्छर्दी मन्दग्नित्वा रुचिच्छर्दी हीनसोत्क्लेशगौरवैः येन सोत्क्लेशगौरवैः लोमहर्षास्य माधुर्य सोमहर्षस्य माधुर्या लेदसंसदनैर्युतम् वेदसंसदनैर्युतम् बहुलं मधुरं स्निग्धम् बहुलं मधुरं स्निग्धम् निष्ठीवति घनं कफम् निष्ठीवति घनं कफम् कासमानो ह्यरुवक्ष कासमानो यरुवक्षा सम्पूर्णमिव मन्यते सम्पूर्णमिव मन्यते अतिव्यवायभाराध्व अतिव्यवयपराध्वा युद्धाश्वगजविग्रहैः युद्धोऽश्वगजविग्रहैः रूक्षस्योर्हक्षतं वृक्षस्यो रक्षतं वायुर् गृहीत्वा कासमावहेत् गृहीत्वा कोसमावहेत् स पूर्वं कासते शुष्कम् स पूर्वं कोसते शुष्कम् ततष्ठीवेत् स शोणितम् ततस्तीवे सशोणितम् कण्ठेन रुजतात्यर्थम् कन्तेन रुजतोद्यर्थम् विरुग्नेनेव चोरसा विरुग्नेनेव चोरसा सूचीभिरिव तीक्ष्णाभिः सूचीभिरिव तीक्ष्णाभिः रुद्यमानेन शूलिना यमोनेन शूलिना दुःखस्पर्शेन शूलेन कस्पर्शेन शूलेन भेदपीडाभितापिना भेदभीतोऽपितोऽपिना पर्वभेदज्वश्वास पर्श्वभेदज्वरश्वासा तृष्णावैश्वर्यपीडितः कृष्णो वैश्वर्यभीतिचा पारावतैवाकूजन् पारोवथ इव कूजन् कासवेगात् क्षतोद्भवात् कासवेगोत्क्षतोद्भवत् विषमासात्म्यभोज्याति शमोऽसोऽद्यपूज्योति व्यवायाद्वेगनिग्रहात् यवोयोद्वेगनिग्रहात् घृणीनां शोचतां नृणाम्
ीनां शोचतां नृणाम् व्यापन्नेग्नौ त्रयो मलाः व्यापन्नेग्नौ त्रयो मला कुपिताक्षयजं कासम् कुपिताक्षयजं कासम् कुर्युर्देहक्षयप्रदम् कुर्यो देहक्षयप्रदम् दुर्गन्धं हरितं रक्तम् दुर्गन्धं हरितं रक्तम् क्षीवेत्पूयोपमं कफम् सेवेत् भूयो भमं कफम् स्थानादुत्कासमानश्च नानादुःखसमानश्च हृदयं मन्यते च्युतम् हृदयं मन्यते च्युतम् अकस्माद् उष्णशीतातो अकस्मात् उष्णशीतोऽर्थो बह्वाशीदुर्बलः कृशः वाशी दुर्बलकृशा स्निग्धाच्छमुखवर्णत्वक् च मुखवर्णत्वात् श्रीमद्दर्शनलोचनः श्रीमद्दर्शनलोचनः पाणिपादतलैश्लक्ष्णैः पाणिपादतलैश्लक्ष्णैः सततासूयको घृणी तततोऽसूयकोत्रिणी ज्वरो मिश्राकृतिस्तस्य ओ मिश्राकृतिस्तस्य पार्श्वरुक्मीनसोरुचिः पार्श्वरूपी न सोरुचि बिन्हसंहतवर्चस्त्वम् न संहतवर्चस्त्वम् स्वरभेदो निमित्ततः स्वरभेदो निमित्तः इत्येष क्षयझः कासः इत्येषा क्षयजकासा हीनानां देहनाशनः हीनानां देहनाशना साध्यो बलवतां वा स्यात् साध्यो बलवतां वा स्यात् याप्यस्त्वेवं क्षतोत्थितः याव्यास्त्वेवं किशतोत्थितः नवौ कदाचित् सिद्ध्येताम् नवो कदाचित् सिद्ध्येताम् एतौ पादगुणान्वितौ एतौ पादगुणान्वितो स्थविराणां जराकासः कविराणां जरकासा सर्वो याभ्यप्रकीर्तितः सर्वो याभ्य प्रकीर्तिता त्रीन् साध्यान् साधयेत् पूर्वान् साध्यान् साधयेत् पूर्वान् पथ्यैर्याप्यांश्च यापयेत् पद्यैर्याभ्यांशयाभयेत् चिकित्सामत ऊर्ध्वं तु चिकित्सामथ ऊर्ध्वं तु शृणुकासनिबर्हिणीम् शृणुकासनिबर्हिणीम् रूक्षस्यानिलजं कासम् वृक्षस्यानिलजं कासम् आदौ स्नेहैरुपाचरेत् आदौ स्नेहैरुपाचरेत् सर्पिर्भिर्बस्तिभिः पेया सर्पिर्भिपस्तिपिपेया योषक्षीररसादिभिः योषक्षीररसादिभिः
वातघ्नसिद्धैः स्नेहाद्यैः वातघ्नसिद्धैः स्नेहाद्यैः धूमैर्लेहैश्च युक्तितः धूमैर्लेहैश्च युक्तितः अभ्यङ्गैः परिषेकैश्च अभ्यङ्गैः परिषेकैश्च स्निग्धैः स्वेदैश्च बुद्धिमान् स्निग्धैः स्वेदैश्च बुद्धिमान् वस्तिभिर्बद्धविड्वातम् भक्तिभिर्बद्धविद्वातम् शुष्कोर्ध्वं चोर्ध्वभक्तिकैः शुष्कोर्ध्वं चोर्ध्वभक्तिकैः गृधैः सपित्तं सकफम् कृतैः सपित्थं सकफम् जयेत् स्नेहविरेचनैः जये स्नेहविरेचनैः कण्टकारी गुडूचीभ्याम् कन्धकारी गुदूचीभ्याम् पृथक् त्रिंशत्फलाद्रसे पृथक् त्रिंशत् फलोद्रसे प्रस्थः सिद्धो घृताद्वात प्रस्थसिद्धो कृताद्वाता कासनुद्वह्निदीपनः वासनुद्वह्निदीपनः इति कण्ठकारी घृतम् इति कन्धकारी कृतम् पिप्पली पिप्पली मूल फली मूला भव्यचित्रकनागरैः श्रव्यचित्रकनागरैः धान्यापाठावचारास्ना नान्यापाथावचारास्ना यष्ट्याः वक्षारहिङ्गुभिः यष्ट्याः पक्षारहिङ्गुभिः कोलमात्रैर्घृतप्रस्थात् कोलमात्रैर्कृतः प्रस्थात् शमूलीरसाढके दशमूलीरसादके सिद्धा चतुर्थिकां पीत्वा सिद्धा चतुर्थिकां भित्वा पेयामण्डं पिबेदनु पेयामन्दं पिबेदनु तच्छ्वासकासहृत्पार्श्व तच्छ्वासकासहृत्पार्श्वा ग्रहणीदोषगुल्मनोत् ग्रहणीदोषगुल्मनूत् पिप्पल्याद्यं घृतं चैतत् फल्याद्यं कृतं चेतात् आत्रेयेण प्रकीर्तितम् आत्रेयेण प्रकीर्तितम् इति पिप्पल्यादिघृतम् इति पिप्पल्यादिघृतम् त्र्यूषणं त्रिफलां द्राक्षाम् योषणं त्रिफलां द्राक्षाम् काश्मर्याणि परूषकम् काश्मर्याणि भरूषकम् द्वे पाठे देवदार्वृद्धिम् पाथे देवता वृत्तिम् स्वगुप्तां चित्रकं षटीम् स्वगुप्तां चित्रकं शतीम् ब्राह्मीं तामलकीं मेदाम् ब्राह्मीं तामलकीं मेदाम् काकनासां शतावरीम् काकनासां शतावरीम् त्रिकण्टकं विदारीं च त्रिकण्टकं विदारीं च दृष्ट्वाकर्षसमं घृतात् इष्ट्वाकर्षसफं कृतात् प्रस्थं चतुर्गुणे क्षीरे
तं चतुर्गुणे क्षीरे शुद्धं कासहरं पिबेत् पित्तं कौसहरं पिबेत् ज्वरगुल्मारुचिप्लीह करगुल्मोरुचिप्लीहा यो हृत्पार्श्वशूलनोत् शिरोहृत्पार्श्वशूलनूत् कामलाशोनिलाष्ठीला कोमलोर्षो नीलशीला ततशोषक्षयापहम् शतशोषक्षयापहम् द्यूषणं नाम विख्यात त्र्यूषणं नाम विख्यातम् एतद्घृतमनुत्तमम् एतत् कृतमनुत्तमम् इति त्र्यूषणाद्यं घृतम् इति त्र्यूषणाद्यं घृतम् द्रोणे पांसाधयेद्रास्नाम् द्रोणे पांसोदयेद्रास्नाम् दशमूलीं शतावरीम् दशमूलीं शतोवरीम् कलिकां मणिकां शांस्तु कलिकामणिकां शांस्तु कुलत्थान् बदरान्यवान् कुलत्थान् बदरान् यवान् तुलार्धं चाजमांसस्य तुलार्धं चाजमांसस्य पादशेषेण तेन च पादशेषेण तेन च घृताढकं समक्षीरम् ताडकं समाक्षीरम् जीवनीयैः फलोन्मितैः जीवनीयैर्फलोन्मितैः सिद्धं तद्दशभिः कल्कैः सिद्धं तत्तशपीखल्कैः नस्य पानानुवासनैः नस्य पानानुवासनैः समीक्ष्य वातरोगेषु समीक्ष्य वातरोगेषु यथावस्थं प्रयोजयेत् यथावस्थं प्रयोजयेत् पञ्चकासान् शिरः कम्पम् पञ्चकोशशिरोकम्पम् शूलं वङ्क्षणयोनिजम् स्थूलं वंशनयोनिजम् सर्वाङ्गैकाङ्गरोगांश्च सर्वाङ्गे गाङ्गरोगांश्च क्लीहोर्ध्वानिलाञ्जयेत् प्राप्लीहोर्ध्वानि लाञ्छयेत् इति रास्नाघृतम् इति रास्नाघृतम् विडङ्गं नागरं रास्ना मृदङ्गं नागरं रास्ना पिप्पलीहिङ्गुसैन्धवम् पिप्पलीहिङ्गुसैन्धवम् भार्गीक्षारश्च तच्चूर्णम् क्षौरश्च तच्चूर्णम् पिबेद्वा घृतमात्रया पिबेत्वा कृतमात्रया सकफे निलजे कासे सकफे नीलजे कासे वासहि काहताग्निषु कासहिक्का हचाग्निषु द्वौ क्षारौ पञ्चकोलानि गौक्षारो पञ्चकोलानि पञ्चैव लवणानि च पञ्चैव लवणानि च षटीनागरकोदीच्य शतीनागरकोदीच्या हल्कं वा वस्त्रगालितम् कल्पं वा वस्त्रगालितम्
पाययेत घृतोन्मिश्रम् पाययेत् घृतोन्मिश्रम् वातकासनिबर्हणम् पाथकासनिबर्हणम् दुरालभां शटीं द्राक्षाम् लपां शतीं द्राक्षाम् गङ्गवेरं सितोपलाम् शृङ्गवेरं सितोफलाम् गृह्यात् कर्कटशृङ्गीं च विद्योत्कर्कटशृङ्गी च दासे तैलेन वातजे पासे तैलेन वातजे दुःस्पर्शां पिप्पलीं मुस्तम् स्पर्शां पिप्पलीं मूसम् भार्गीं कर्कटकीं शटीम् हार्गीं कर्कटकीं शतीम् पुराणगुडतैलाभ्याम् पुराणाकुदतैलाभ्याम् नितं वापि लेहयेत् चूर्णितं वापि लेहयेत् विडङ्गं सैन्धवं कुष्ठम् मृदङ्गं सैन्धवं कुशम् योषं हिङ्गुमनःशिलाम् योषं हिङ्गुमनःशिलाम् मधुसर्पिर्युतं कास मधुसर्पिर्युतं कासा काश्वासं जयेत् लिहन् काशोऽसं जयेद्लिहम् चित्रकं पिप्पलीमूलम् रकं पिप्पलीमूलम् व्योषं हिङ्गुदुरालभाम् योषं हिङ्गुदुरालभाम् शटीं पुष्करमूलं च शतीं पुष्करमूलं च प्रेयसीं सुरसां वचाम् प्रेयसीं सुरसां वचाम् भार्गीं छिन्नरुहां रास्नाम् गार्गीं चिन्नरुहां रास्नाम् शृङ्गीं द्राक्षां च कार्षिकान् शृङ्गीं द्राक्षां च कार्षिकान् कल्कानर्धतुलाक्वाथे कल्कान् अर्धचुलक्वाथे निदिग्ध्याफलविंशतिम् निदिग्ध्य फलविंशतिम् दत्त्वा मत्स्यण्डिकायाश्च दत्त्वा मत्स्यन्दिकायाश्च घृताच्च कुडवं पिबेत् पचेत् घृताचकुदवं पचेत् सिद्धं शीतं पृथक् क्षौद्र सिद्धं शीतं पृथक् श्रोत्रा पिप्पलीकुडवान्वितम् पिप्पलीकुदवान्वितम् चतुष्फलं तु गाक्षीर्यात् चतुष्फलं तु गाक्षीर्यात् पूर्णितं तत्र दापयेत् पूर्णितं तत्र दापयेत् लेहयेत् कासहृद्रोग लेहयेत् कासहृद्रोगा वासगुल्मनिवारणम् कासगुल्मनिवारणम् इति चित्रकादिलेहः इति चित्रकादिलेहः दशमूलीं स्वयं गुप्ताम् दशमूलीं स्वयं गुप्ताम् शङ्खपुष्पीं शटीं बलाम् शङ्खपुष्पीं शतीं बलाम् हस्तिपिप्पल्यपामार्ग अस्ति पिप्पल्यपामार्गा पिप्पलीमूलचित्रकान् पिप्पलीमूलचित्रकान् भार्गीं पुष्करमूलं च
और्गीं पुष्करमूलं च द्विफलां शम्यवाढकम् द्विफलां शम्यवादकम् हरितकीशतं चैकम् हरितकीशतं चैकम् जले पञ्चाढके पचेत् जले पञ्चोदके पचेत् यवैस्विन्नैः कषायं तम् यवै स्विन्नैर्घशोऽयं तम् पूतं तच्चाभयाशतम् भूतं तच्छोभयोशतम् पचेद्गुडतुलां दत्त्वा पचेत् गदचुलां दत्त्वा पचेद्गुडतुलां दत्त्वा पचेत् गुदचुलां दत्त्वा उडवं च पृथग् घृतात् उदवं च पृथक् धृतात् तैलात् स पिप्पलीचूर्णात् तैलोसपिप्फलीचूर्णात् सिद्धशीते च माक्षिकात् पित्तशीते च मोक्षिकात् लिह्याध्वे चाभये नित्यम् त्वे चोभये नित्यम् अथ काधेद्रसायनात् अथ कोदे रसायनात् तद्वलीपलितं हन्ति तत्त्वलीफलितं हन्ति वर्णायुर्बलवर्धनम् वर्णोयुर्बलवर्धनम् पञ्चकासान् क्षयं श्वासम् पञ्चकोशाञ्चयं श्वासम् हिक्कां च विषमज्वरम् इक्ष्वां च विषमज्वरम् अन्यात् तथार्शो ग्रहणी अन्यो तथा शूर्गग्रहणी हृद्रोगारुचिपीनसान् हृद्रोगरुचिपीनसान् अगत्स्य विहितं श्रेष्ठम् अगस्त्यविहितं श्रेष्ठम् रसायनमिदं शुभम् रसायनमिदं शुभम् इति अगत्स्य हरितकी इति अगस्त्यहरितकी सैन्धवं पिप्पलीं भार्गीम् सैन्दवं पिप्पलीं भार्गीम् शृङ्गवेरं दुरालभाम् शृङ्गवेरं दुरालभाम् ताडिमाम्लेन कोष्णेन दादिमाम्लेन चोष्णेन भार्गीनागरमम्बुना भार्गीनगरमम्बुना पिबेत् खदिरसारं वा पिबेत्कदिरसारं वा मदिरादधिमस्तुभिः मतिरोदधिमस्तुभिः अथवा पिप्पलीकल्कम् अथवा पिप्पलीकल्कम् घृतभृष्टं ससैन्धवम् कृतपृष्ठं ससैन्धवम् शिरसः पीडने स्रावे शिरसपीडने स्रावे नासाया हृदि ताम्यति नासाय हृदि थाम्यति कासप्रतिश्यायवताम् कासप्रतिश्यायवताम् धूमं वैद्यप्रयोजयेत् धूमं वैद्य प्रयोजयेत् दशाङ्गुलोन्मितां नाडीम् दशाङ्गुलोन्मितां नादीम् अथवाष्टाङ्गुलोन्मिताम् अथवाष्टाङ्गुलोन्मिताम् शरावसम्पुटच्छिद्रे
शरोवसम्पुतच्चेत्रे कृत्वा जिह्नां विचक्षणः कृत्वा जिह्नां विचक्षणः वैरेचनं मुखेनैव वैरेचनं मुखेनैव कासवान् धूममापिबेत् कासवान् धूममापिबेत् तमुरः केवलं प्राप्तम् तमुरः केवलं प्राप्तम् मुखेनैवोद्वमेत् पुनः मुखेनैवोद्वमेत् पुनः सह्यस्य तैक्ष्ण्याद्विच्छिद्य यस्य तैक्ष्णयाद्विच्छिद्य सह्यस्य तैक्ष्ण्याद्विच्छिद्य यस्य तैक्ष्णयाद्विच्छिद्य श्लेष्माणमुरसि स्थितम् रेष्मानमुरसि स्थितम् निष्कृष्य शमयेत् कासम् कृष्य शमयेत् कासम् वातश्लेष्मसमुद्भवम् वातश्लेष्मसमुद्भवम् मनः शिलालमधुक मनःशिलोलमधुका मांसीमुस्तेत् गुधै पिबेत् मांसीमुस्तेङ्गुदै पिबेत् धूमं तस्यानुचक्षीरम् धूमं तस्यानुचक्षीरम् सुखोष्णं सगुडं पिबेत् सुपोष्णं सगुदं पिबेत् एष कासान् पृथक् दोष एष कासान् पृथक् दोषा सन्निपातसमुद्भवान् सन्निपातसमुद्भवान् धूमोऽहन्यादसंसिद्धान् धूमोऽहन्योदसंसिद्धान् अन्यैर्योगशतैरपि अन्यैर्योगशतैरपि प्रपौण्डरीकं मधुकम् प्रपौण्डरीकं मधुकम् शार्ङ्गेष्टां समनः शिलाम् शाङ्ग्रेष्टां समनशिलाम् मरिचं पिप्पलीं द्राक्षाम् मरीचं पिप्पलीं द्राक्षाम् एलां सुरसमञ्जरीम् एलां सुरसमञ्जरीम् कृत्वा वर्तिं पिबेद्धूमम् कृत्वा वर्तीं पिबेत् धूमम् सौमचेलानुवर्तिताम् ओमचेलानुवर्तिताम् घृताक्तामनुचक्षीरम् कृताक्तामनुचक्षीराम् गुडोदकमथापि वा उदोदकमथोऽपि वा मनः शिलैलामरिच मनःशिलैलामरिचा ताराञ्जनकुटन्नटैः ताराञ्जनकुतन्नतैः वंशलेखनसेव्याल वंशलेखनसेव्याला कोमलक्तकरोहिषैः सोमलक्तकरोहिषैः पूर्वकल्पेन धूमोऽयम् स्वकल्पेन धूमोऽयम् सानुपानो विधीयते तानुभानो विधीयते मनः शिलाले तद्वच्च मनःशिलोले तद्वच्च पिप्पलीनागरैः सह पिप्पलीनागरैः सह वगैङ्गुदी बृहत्यौ द्वे
गङ्गुति बृहत्यो द्वे कालमूली मनःशिला कालमूली मनःशिला कार्पासास्थ्यश्वगन्धा च कार्पसोऽसत् कार्पासास्थ्यश्वगन्धा च कार्पसोऽस्यश्वगन्धा च धूमः कासविनाशनः धूमकासविनाशनः ग्राम्यानुपौदकैशाली राम्यानुपोदकैशाली यवगोधूमषष्टिकान् यवगोधूमषष्टिकान् रसैर्माशात्मगुप्तानाम् रतैर्माशात्मगुप्तानाम् दूषैर्वा भोजयेद्हितान् दोषैर्वा भोजयेत्ति तान् यवानी पिप्पली बिल्व यवानी पिप्पली बिल्वम् मध्यनागरचित्रकैः मध्यनागरचित्रकैः रास्नाजाजी पृथक् पर्णीम् रास्नाजाजी पृथक् पर्णी पलाशषटिपौष्करैः पलाशशतिपौष्करैः स्निग्धां ललवणां सिद्धाम् तां ललवनां सिक्ताम् पेयामनिलजे पिबेत् पेयामनिलजे पिबेत् कटिहृत्पार्श्वकोष्ठार्ती कटिहृत्पार्श्वकोष्ठार्थी वासहिका प्रणाशिनीम् वासहिका प्रणाशिनीम् दशमूलरसे तद्वत् दशमूलरसे तद्वत् पञ्चकोलगुडान्विताम् पञ्चकोलगुदान्विताम् सिद्धां समतिलां दद्यात् वित्तां समतिलां दद्यात् क्षीरे वापि ससैन्धवाम् क्षीरे वापि ससैन्धवाम् मात्स्यकौक्कुटवाराहैः मात्स्यकौकुटवाराहैर् आमिषैर्वा घृतान्विताम् आमिषैर्वा कृतान्विताम् सिद्धां ससैन्धवां पेयाम् वित्तां ससैन्धवां पेयाम् वातकासी पिबेन्नरः वातकासी पिबेत् नरः वास्तुको वायसी शाकम् वास्तुको वायसी शाकम् मूलकं सुनिषण्णकम् मूलकं सुनिषण्णकम् स्नेहात् तैलादयो भक्ष्याः स्नेहास्तैलादयो भक्ष्या तीरेक्षुरसगौडिकाः क्षीरेक्षुरसगौदिका दध्यारनालाम्लफल दत्योरनोलाम्लफला प्रसन्नापानमेव च प्रसन्नोपानमेव च शस्य देवातकासेषु स्वाद्वं ललवणानि च त्वं ललवनानि च इति वार्तकासचिकित्सा। इति वातकासचिकित्सा। Okay. Thank you so much. Okay, today we discussed about Kasa. What is Kasa? Its causative factors, its Lakshana,
and 5 types of Kasa, and what are the Lakshanas of those 5 types of Kasa. And we chanted today mainly about Vata Kasa Chikitsa, treatment of Vataja type of Kasa. In that, some main yogas we learned like Pipalyadi Ghrita, Chitrakadi Leha, Agatsya Harita Ki Rasayana, and Dhumapana Chikitsa. And what are the pathas or diet for Vataja Kasa? Tomorrow we will study about other Kasa Chikitsa. Or day after tomorrow. The day after tomorrow. Thank you. Thank you so much. Thanks you all for joining us. Bye bye. Bye.